ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु स्वार्थिकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे तत्र अस्माभिः सर्वादौ तावत् विभाषाञ्चेरदिक्स्त्रियाम् इत्यत्र सूत्रे यानि प्रत्युदाहरणानि उक्तानि तानि प्रत्युदाहरणानि विचारितानि साधितानि च। ततश्च तदनन्तरं सूत्रं पठितं जात्यन्ताच्च बन्धुनि इति। नाम जात्यन्तात् शब्दात् बन्धुनि वाच्ये च प्रत्ययः भवति स्वार्थिकः ब्राह्मणजातीयः इति उदाहरणं तत्र दृष्टं। ततः तत्र बन्धुनि किम् इति प्रत्युदाहरणं दृष्टं। ब्राह्मणजातिः शोभना इति। ततः जातेर्व्यञ्जकं द्रव्यं बन्धुशब्देन अत्र विवक्षितं वर्तते। कुतः नपुंसकलिङ्गे व्यवहृतत्वात् अथवा सूत्रे प्रयुक्तत्वात्। तदनन्तरं सूत्रमस्माभिः पठितं स्थानान्तात् विभाषा सस्थानेन इति चेत् इति। तत्र स्थानेन तुल्येन चेत् स्थानान्तम् अर्थवत् स्यात्, किञ्च तत्र स्थानान्तात् छ प्रत्ययः विकल्पेन भवेत् भवति इति। तुल्यरूपेण अर्थेन यदि स्थानान्तं शब्दस्वरूपम् अर्थवत् भवति तदा स्थानान्तात् छो वा स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। उदाहरणं पित्रातुल्यः पितृस्थानीयः पितृस्थानः नाम च प्रत्ययपक्षे पितृस्थानीयः, पुनश्च पितृस्थानः नाम च प्रत्ययाभावपक्षे पितृस्थानः इत्यपि उदाहरणं तत्र अस्माभिः दृष्टम्। ततः तत्र अग्रे तत्र प्रत्युदाहरणं दृष्टं यत् सस्थानेन इति किं नाम सस्थानेन तुल्येन इति खलु तस्य अर्थः दृष्टः। तन्न उच्यते इति तर्हि गोस्थानम् इत्यादिषु न भवति। नाम तत्र तुल्यत्वस्य अप्रतीतिः भवति, तुल्यत्वस्य प्रतीतिरेव न भवति। अतः कृत्वा तत्र च प्रत्ययो न भवति, तत्र गोस्थानम् इत्येव उच्यते। तदनन्तरम् अनुगादिनष्ठक् इति सूत्रम् अस्माभिः पठितं। स्वार्थे ठक् प्रत्ययः भवति अनुगादिन् इत्यस्मात् शब्दात् इति तस्य अर्थः दृष्टः। अनुगदति इति अनुगादि, सः एव आनुगादिकः भवति इति उदाहरणं तत्र अस्माभिः दृष्टं। ततः विसारिणो मत्स्ये इति सूत्रम् अग्रे अस्माभिः पठितम्। अणस्यात् नाम मत्स्यार्थे गम्यमाने अण इत्यस्मात् शब्दात् क्षन्तव्यः विसारिन् इत्यस्मात् शब्दात् स्वार्थिकः अण इति प्रत्ययः भवति इति भावः। अर्थात् विसारिन् शब्दः यदा मत्स्यार्थे प्रयुक्तः भवति इति भावः। मत्स्यार्थे अविधेये विसारिन् इति शब्दात् अण प्रत्ययः, अतः वैसारिणः इति। विचरणं करोति जले यः मीनः सः वैसारिणः इत्यपि उच्यते। तत्र इनण्यनपत्ये इत्यनेन प्रकृतिभावः भवति, तच्च सूत्रम् अस्माभिः पूर्वमेव पठितम्। अतः तत् अस्माभिः अत्र नाम इदं सूत्रम् अस्य उदाहरणं च इत्थं पठितं। तत्र प्रत्युदाहरणमपि दृष्टं। मत्स्ये इति किं विसारी देवदत्तः। मत्स्यार्थः यत्र न भवति तत्र तु अयम् अणप्रत्ययः न भवति, तत्र तु विसारी इत्येव प्रयोगः भवति। नाम विसारिन् शब्दस्य प्रथमाविभक्तेः एकवचने विसारी इति एतावदेव उच्यते, तावदेव। ततः तत्र सूत्रम् अस्माभिः आरब्धं सङ्ख्यायाः क्रियाभ्यः वृत्तिगणने कृत्वसुच् इति। अस्य सूत्रस्य पदच्छेदः दृष्टः। अन्यः विशेषः तु सर्वोऽपि अधुना द्रष्टव्यः वर्तते।
गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। मत्स्ये विद्यमानात् विसारिन् शब्दात् स्वार्थे अण् स्यादित्यर्थः। वैसारिण इति इनण्यनपत्ये इति प्रकृतिभावात् टिलोपो न सङ्ख्यायाः एव। एतावान् विषयः अस्माभिः तत्र गते पाठे पठितः। अधुना तावत् अस्य पाठस्य क्षन्तव्यः अस्य प्रकरणस्य तद्धितेषु स्वार्थिकप्रकरणस्य तत्र नवमः पाठः अस्माकं क्रमे अग्रे आरब्धो भवति। समीचीनम्। अतः प्रकृते अधुना तत्र सङ्ख्यायाः क्रियाभ्यः वृत्तिगणने कृतसुचिति सूत्रमादाय विमर्शः कर्तव्यः वर्तते। प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अधिकाराः अनुवर्तन्ते। व्याख्यातारम् अनुसरामः। कथयति अभ्यावृत्तिशब्देन यदि द्वितीयादिप्रवृत्तिः गृह्येत, अभ्यावृत्तिशब्दः यः अस्ति तेन द्वितीयादिप्रवृत्तिः नाम प्रथमा प्रवृत्तिः, द्वितीया प्रवृत्तिः, तृतीया प्रवृत्तिः, चतुर्थी प्रवृत्तिः एवं रीत्या कथयति। तदा चतुर्वारं पाकप्रवृत्तौ त्रिः पचति इति स्यात् इत्यतः आह अभ्यावृत्तिर्जन्म इति। एवं खलु, नाम यः अर्थः उक्तः सः नापेक्षितः। पश्यन्तु, अभ्यावृत्तिशब्देन यदि द्वितीयादिप्रवृत्तिः गृह्येत, नाम द्वितीयादयः याः प्रवृत्तयः वर्तन्ते ताः यदि गृह्येरन्, प्रथमा प्रवृत्तिः या वर्तते सा तु न गृह्येत। द्वितीया प्रवृत्तिः, तृतीया प्रवृत्तिः, नाम तत्र बह्व्यः प्रवृत्तयः वर्तन्ते। तत्र द्वितीया प्रवृत्तिः इत्यतः आरभ्य याः प्रवृत्तयः वर्तन्ते तासां ग्रहणम् अभ्यावृत्तिशब्देन भवेत्। आवृत्तिशब्दात् पूर्वम् अभीति उपसर्गयोजनसामर्थ्यात् भवेत् इति यदि अर्थम् अत्र अभ्यावृत्तिशब्दस्य कुर्याम तर्हि तु कथयति तदा चतुर्वारं पाकप्रवृत्तौ, नाम वारचतुष्टयं केनापि पाकः कृतः, चतुर्वारं पाकप्रवृत्तौ त्रिः पचति इति स्यात्। नाम पाकः चतुर्वारं जातः, परन्तु प्रयोगः कः भविष्यति? त्रिः इति प्रयोगः कृत्वा सुजर्थे सुच् प्रत्ययान्तः त्रिः इति प्रयोगः भविष्यति। स च सुच् अचिरेण अग्रे पठिष्यते। द्विस्त्रिश्चतुरिति कृत्वोऽर्थ इति सूत्रपठनवेलायाम् अस्माभिः एतेषां प्रत्ययानां नाम कृतसुचः सुचः च प्रत्ययस्य तत्र स्मरणं कृतमासीत्। सन्धिप्रकरणे भवन्तः स्मरेयुः। एवमेव मध्ये मध्ये तत्तत् प्रकरणे प्रसङ्गानुरोधेन मिथस्सम्बन्धवशाद्वा एतेषाम् अस्माभिः तत्र स्मरणं कृतम् आसीत्। कृत्वसुचः सुचौ वा, परन्तु पठनम् अधुना कुर्वन्तः स्मः। तर्हि अत्र पश्यन्तु, सूत्रार्थः ज्ञातव्यः वर्तते। एतावता नाम अभ्यावृत्तिः इत्यस्य अर्थं यदि भवन्तः एवं गृह्णन्ति चेत् अपेक्षितार्थः न लप्स्यते। पाकक्रिया वारचतुष्टयं प्रवृत्ता भविष्यति, परन्तु तत्र द्वितीयातः एव परिगणने प्रत्ययविधानं भविष्यति। तदेव उक्तं खलु, नाम अभ्यावृत्तिशब्देन यदि द्वितीयादिप्रवृत्तिः गृह्येत, प्रथमा न गृह्येत इति भावः। आदिशब्देन अन्याः सर्वाः अपि अग्रे यावत्यः प्रवृत्तयः वर्तन्ते। तदा पाकः वारचतुष्टयं प्रवृत्तः, परन्तु तत्र द्वितीयादिप्रवृत्तेः ग्रहणात् तत्र तिसृणाम् एव प्रवृत्तीनां तत्र ग्रहणं भविष्यति। अपि च त्रिशब्दादेव तत्र सुच् प्रत्ययः भविष्यति। तत्तु अनिष्टं।
वारचतुष्टयं यदि पाकः जातः तर्हि चतुर् इति शब्दादेव सुच् प्रत्ययः वक्तव्यः। चतुः इति प्रयोगः यः अस्ति सः वक्तव्यः। सुच् अर्थात् कृत्वसुचः अर्थे विधीयमानः प्रत्ययः। सद्यः तु वयं कृत्वसुचमेव पठन्तः स्मः, परन्तु कृत्वसुचः अर्थः कः, कस्मिन् अर्थे अयं प्रत्ययः भवति इति अस्माभिः अत्र द्रष्टव्यम्। अतः किमाह अभ्यावृत्तिर्जन्मेति मूले पश्यामः। सूत्रार्थः उक्तः खलु अभ्यावृत्तिर्जन्म। नाम अभ्यावृत्तिः इत्यस्य अर्थः भवति जन्म। जन्म नाम उत्पत्तिः, एवं खलु। जन्म च सकृदेव भवति इति नास्ति खलु। जन्म पुनः पुनः भवति, पुनरपि जन्म पुनरपि मरणं, पुनरपि जननं पुनरपि मरणम्, एवं खलु। अस्तु पश्यामः। अभ्यावृत्तिर्जन्म नाम उत्पत्तिः। सद्यः अत्र अर्थः ग्राह्यः। अग्रे कथयति क्रियाजन्म गणनवृत्तेः। क्रियायाः जन्म क्रियाजन्म नाम क्रियायाः अभ्यावृत्तिः क्रियाभ्यावृत्तिः अर्थात् क्रियायाः जन्म इति भावः। तदनन्तरं गणनशब्दः वर्तते खलु मूले, गणनवृत्तेः, एवं खलु। नाम क्रियाजन्मगणनवृत्तेः अर्थात् क्रियायाः उत्पत्तेः अर्थात् अभ्यावृत्तेः गणनायै अथवा गणनां कर्तुं यः संख्याशब्दः प्रयुक्तः वर्तते, पश्यन्तु, संख्याशब्दात् स्वार्थे नाम तस्य स्वस्य अर्थः कः अस्ति अधुना। संख्याशब्दस्य स्वस्य यः अर्थः स एव तस्य स्वस्य अर्थः। भवन्तः वदेयुः किं भोः किमिदं कथयति। अर्थात् एकः इत्यनेन किं गृह्यते? एकत्वार्थः अथवा एकसङ्ख्यार्थः गृह्यते वा न वा? द्वि इत्यनेन तत्र द्वयोः अर्थः गृह्यते, त्रि इत्यनेन त्रयाणाम् अर्थः गृह्यते। इत्येवं रीत्या अर्थानां ग्रहणं तत्र तत्र भवति किल, वा न वा? तर्हि प्रकृते अपि तत्र वयं क्रियायाः या वर्तते, क्रियायाः जन्म यद् वर्तते तस्य गणनवृत्तेः या संख्या वर्तते, नाम संख्यायाः स्वकीयः यः अर्थः वर्तते, नाम इदानीं संख्याशब्दः अत्र क्रियाजन्मगणनवृत्तिः स्वीक्रियमाणः वर्तते। तस्य अर्थः क्रियाजन्मगणनाय क्रियाजन्मगणनपरकः अर्थः इदानीं संख्यावाचकस्य शब्दस्य अत्र ग्राह्यः, वा न वा? क्रियाजन्मगणनवृत्तिः यः संख्याशब्दः तस्मात् स्वार्थे अर्थात् क्रियाजन्मगणनत्वम् एव इदानीं संख्यायाः अर्थः जातः वर्तते इति भावः। कथयति स्वार्थे कृत्वसुच् स्यात्, नाम तादृश अर्थोपेतस्य संख्यावाचकस्य अथवा तादृशात् अर्थोपेतात् संख्यावाचकात् शब्दात् अयं कृत्वसुच् प्रत्ययो भवति इति भावः। सम्यक्। व्याख्याता किं कथयति पश्यामः। उपसर्गवशात् वृत्तुवर्तने इति धातोः उत्पत्तौ वृत्तिः इति भावः। नाम अभ्यावृत्तिः धातुः कः? वृत्तुवर्तने, तस्मात् प्रत्ययः कः कृतः वर्तते? क्तिन् प्रत्ययः। उपसर्गः कः वर्तते? अभि। एकः एव न, उपसर्गद्वयं वर्तते। अभि आ वृत्ति अभ्यावृत्ति। तर्हि
एवं रीत्या उपसर्गकारणात् प्रकृते वृत्तवर्तने इति धातोः उत्पत्त्यर्थः स्वीक्रियते, नाम जननार्थः स्वीक्रियते इति भावः, जन्मार्थः स्वीक्रियते इति भावः। एवं खलु? तर्हि सरलतया अर्थः इतोपि अवगन्तव्यश्चेत् क्रियायाः यदा पुनः पुनः प्रवृत्तिः अथवा आवृत्तिः जायते तस्याः आवृत्तेः गणनाय अथवा गणनायै अथवा तस्याः आवृत्तेः अर्थे तस्याः आवृत्तेः गणनार्थे विद्यमानः यः संख्यावाचकः शब्दः स्वीक्रियमाणः वर्तते तस्मात् स्वार्थे कृत्वसूचिप्रत्ययः भवति। नाम स्वार्थः एव इदानीं संख्यावाचकस्य कः अस्ति अथवा तत्प्रसङ्गानुरोधेन तस्य स्वार्थः कः, अर्थात् क्रियाजन्मगणनवृत्तिः, क्रियाजन्मगणनं, क्रियायाः उत्पत्तिः या वर्तते अथवा आवृत्तिः वर्तते, पुनः पुनः या क्रिया जायमाना वर्तते तस्याः गणनं, पुनः पुनः इति अर्थः कुतः जायते इति चेत् गणनं कर्तव्यं खलु। गणनं च एकस्याः सकृत्प्रवृत्तायाः क्रियायाः अपि भवितुम् अर्हति, वारद्वयं प्रवृत्तायाः क्रियायाः अपि भवितुम् अर्हति, वारत्रयं प्रवृत्तायाः क्रियायाः अपि भवितुम् अर्हत्येव। सरलतायै तथा सूत्रार्थः उच्यते यत् क्रियायाः पुनः पुनः आवृत्तेः गणना तादृशगणनार्थे विद्यमानसंख्यावाचकात् शब्दात् स्वार्थे कृत्वसूचिप्रत्ययः भवति इति भावः। सम्यक्। ततः कथयति कृत्वसूचिचकारः इति उकारः उच्चारणार्थः। अन्ते यः चकारः पठ्यते सः इति संज्ञकः वर्तते। सकारोत्तरवर्ती यः उकारः वर्तते सः तु उच्चारणार्थकः वर्तते। सम्यक्। ततः तत्र तद्धितश्च सर्वविभक्तिः इत्यत्र कथयति इत्यत्र तसिलादिषु परिगणनात् कृत्वोर्थानाम् अव्ययत्वम्। एवं किल, तद्धितश्च सर्वविभक्तिः इति च सूत्रम् अस्माभिः पूर्वं पठितमेव वर्तते। अतः कृत्वोर्थाः ये वर्तन्ते तेषां कृत्वोर्थानाम् अव्ययत्वं भवति इति। सम्यक्। उदाह्रियते पञ्चकृतो भुङ्क्ते, क्षन्तव्यः पञ्चकृत्वो भुङ्क्ते। कोऽर्थः नाम प्रयोगः कः साधनीयः, पञ्चकृत्वः, तद् अव्ययं वर्तते। कथयति पञ्चत्वसङ्ख्याकोत्पत्तिविशिष्टा भोजनक्रिया इत्यर्थः। नाम तादृशी भोजनक्रिया या पञ्चत्वसङ्ख्यकोत्पत्तिविशिष्टा भवति। नाम पञ्च पर्यायेषु अथवा पञ्चवारान् प्रवृत्ता या भोजनक्रिया, पञ्चवारम् अहं भुक्तवान् इति यदि कथयामि तर्हि तत्र कृत्वसूचिप्रत्ययः तादृश अर्थस्य कथनाय विधेयः। किम्, अहं पञ्चकृत्वः भुक्तवान् अर्थात् अहं पञ्चवारं भुक्तवान् इति भावः। एवं खलु। ततः एवमेव षट्कृत्वः सप्तकृत्वः अत्र पञ्चकृत्वः भुङ्क्ते इति यत् रूपम् अस्माभिः साधितं वर्तते किल, तत्र पञ्चवारान् भुङ्क्ते इति अर्थपरकः विग्रहः कर्तुं शक्यते। अर्थस्य बोधनाय वस्तुतः अलौकिकविग्रहस्तु पञ्चन् शस् एतावदेव, यतः बहुवचनान्ततया विवक्षितं तत्र द्वितीयायां भुजेः सकर्मकत्वाच्च, नाम भुजधातोः सकर्मकत्वाच्च। अतः तत्र पञ्चन् कृत्वसुच्, पञ्चन् कृत्वसुचः कृत्वस् इति अवशिष्यते। न लोपः प्रातिपदिकान्तस्य इत्यनेन पञ्चन् इत्यस्य लोपः भवति। कुतः, तस्य पदत्वमपि भवति, यतः कृत्वसुच् एषः स्वादिः वर्तते वा न वा। अतः तत्र
कृदन्तत्वेन क्षन्तव्यः प्रातिपदिकान्तत्वेन पदान्तत्वेन च न लोपः प्रातिपदिकान्तस्य इति प्रवर्तते पञ्चकृत्व क्षन्तव्यः कृत्वस् पञ्चकृत्वस् ततः सस्य ऋत्वे विसर्गे सति पञ्चकृत्वः इति प्रयोगः तत्र सिद्धो भवति। सम्यक्। ततः अर्थः उक्तः एव। एवम् अन्यानि अपि उदाहरणानि षट्कृत्वः सप्तकृत्वः अष्टकृत्वः नवकृत्वः दशकृत्वः एकादशकृत्वः अग्रे गच्छन्तः भवन्तु शतकृत्वः पञ्चाशत्कृत्वः 50 वारान् भुङ्क्ते इति वा अर्थः तत्र। समीचीनम्। ततः अत्र एका जिज्ञासा भवतां स्यात् संख्यावाचकः शब्दः एव ग्राह्यः तदर्थम् 1 2 3 4 एतेषु कश्चन शब्दः कुतो न गृहीतः इति चेत् तेभ्यः कृत्वसुजर्थे एव कृत्वसुजर्थः कः संख्यायाः क्रियाभ्यः वृत्तिगणनार्थः कृत्वसुजः अर्थः। वस्तुतः संख्यायाः सः अर्थः भवति तस्मिन् अर्थे कृत्वसुचि विधीयते इति भावः। संख्यायाश्च अर्थः सः विवक्षानुसारं भवति प्रसङ्गानुरोधेन वा एवं किल। ततः संख्यायाः किमिति नाम प्रत्युदाहरणम् उच्यते मूले संख्यायाः किं भूरिवारान् भुङ्क्ते नाम संख्यावाचकात् शब्दादेव एषा व्यवस्था वर्तते। कथयति व्याख्याता गणने वृत्तिः संख्याशब्दानाम् एव इति प्रश्नः। गणनं तु संख्याशब्दाः येन सन्ति तैः शब्दैः अपि कदाचित् शक्येत वा न वा, परन्तु गणने वृत्तिः या वर्तते सा तु संख्याशब्दानाम् एव भवति अन्येषां न भवति। कथयति भूरिवारान् भुङ्क्ते इति कथयति भूरिशब्दः बहुशब्दपर्यायः वारशब्दस्तु समभिव्याहृतक्रियापर्याप्ते काले वर्तते इति। भूरिशब्दः यः वर्तते सः बहुशब्दपर्यायः वर्तते नाम बहुशब्दस्य अर्थे प्रयुज्यते। वारशब्दः यः वर्तते सः समभिव्याहृतक्रियापर्याप्ते काले वर्तते। नाम या क्रिया वर्तते क्रियायाः कालः यः वर्तते समभिव्याहृतक्रियापर्याप्ते काले क्रियया पर्याप्तः यः कालः भवति आप्तः यः कालः भवति तादृशकालार्थे वारशब्दः अत्र प्रयुज्यते इति भावः। कथयति कालाध्वनोरत्यन्तसंयोगे इति द्वितीया तेन द्वितीया भवति क्व पञ्चवारान् नैव भूरिवारान् इति। कृत्वसुजन्तास्तु अव्ययानि भवन्ति इत्युक्तमेव। अतः ततः अपि सुबुत्पत्तिः परन्तु तत्र अव्ययादाप्सुपः इत्यनेन सुपां लुग् भवति इति भावः तावदेव। एवं किल समभिव्याहारः अर्थात् समभिव्याहृतकालार्थे इत्युक्तं खलु। तत्र प्रकृते सहितः नाम साहित्यम् इति अर्थः स्वीकर्तुं शक्यते। नाम सहितक्रिया पर्याप्ते काले वर्तते नाम या तत्र क्रिया जायमाना वर्तते खादनक्रिया वा भोजन धावनक्रिया वा क्रीडनक्रिया वा खादनार्थे एव कृत्वसूचः प्रयोगः कर्तव्यः इति नास्ति तद्भिन्नार्थेपि नाम खादनक्रियायां गम्यमानायाम् एव कृत्वसूचिप्रत्ययः इति न अन्यविधक्रियागम्यमानायामपि कृत्वसूचः प्रयोगः भवितुमर्हति। यतः अहं दिवसे 10 कृत्वः पठामि 20 कृत्वः
लिखामि इत्येवं रीत्या प्रक्रियान्तरमाश्रित्यापि प्रत्ययः भवितुम् अर्हति। अतः समभिव्याहृतक्रिया पर्याप्ते काले, नाम तत्र भूरिशब्देन सह या तत्र क्रिया पठिता वर्तते तस्याः कालार्थं वक्तुं प्रकटयितुम् अत्र वारशब्दः प्रयुक्तः वर्तते इति भावः। अस्तु, कालाध्वनोरत्यन्तसंयोगे इति तु उक्तमेव, अग्रे कथयति बहुकालेषु कार्त्स्येन व्याप्ता भोजनक्रिया इति अर्थः। कस्य? भूरिवारान् इत्यस्य। भूरिशब्दः बहुवाचकः इत्युक्तमेव, अतः बहुकालेषु कार्त्स्येन व्याप्ता, समग्रतया व्याप्ता या भोजनक्रिया सः अर्थः भवति भूरिशब्दस्य। कथयति भोजनबहुत्वं तु अर्थात् गम्यते, नाम अत्र भोजनस्य बहुत्वं तु अर्थात् अवगतं भवति इति। तथा च वारशब्दोऽयं न गणनवाची। प्रकृते वारशब्दः यः वर्तते सः गणनवाची नास्ति। भूरिशब्दोऽपि न संख्याशब्देन गृह्यते। वा भूरिशब्दः यः वर्तते सोऽपि संख्याशब्देन न गृह्यते। कथयति बहुगणवतुडतिसंख्या इत्यत्र बहुग्रहणेन तत्पर्यायस्य असंख्यात्वबोधनात्। नाम बहुशब्दस्य एव संख्यात्वं भवति, बहुशब्दपर्यायशब्दः यः वर्तते भूरि इति तस्य तु संख्यात्वं न भवति। एवं खलु। कथयति अतोऽत्र न कृत्वसुच। अतः भूरिशब्दात् कृत्वसुच, भूरिकृत्वः इति प्रत्ययो न भवति। अतः भूरिकृत्वः भुङ्क्ते इति प्रयोगः भवितुं नार्हति। बहुकृत्वः भुङ्क्ते इति तु भवितुम् अर्हति, अतः तस्य संख्यात्वं वर्तते बहुगणवतुडतिसंख्या इत्यनेन। समीचीनम्। अग्रे किमुक्तं? मूले मूले उक्तः विचारः सम्पन्नः। प्रत्युदाहरणविषये उक्तमासीत्, तच्च अस्माभिः साधितमेव। समीचीनं। ततः अग्रे तत्र सूत्रम् अग्रिमम् अस्ति, तत् पठनीयम् अस्ति। तच्च एवं द्वित्रिचतुर्भ्यः शुच् इति। तत्र सूत्रे द्वे पदे स्तः। द्वित्रिचतुर्भ्यः इति एकं पदं भवति, शुच् इति च अपरं पदं भवति। कथं विग्रहः? द्वौ च त्रयश्च चत्वारश्च द्वित्रिचत्वारः तेभ्यः द्वित्रिचतुर्भ्यः। पञ्चम्यन्तं, पञ्चमी बहुवचनान्तम् इदं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तम्। शुच्, शुच् इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। ततः प्रकृतसूत्रं प्रति संख्यायाः क्रियाभ्यः वृत्तिगणने कृतसुच् इत्यस्मात् सूत्रात् संख्यायाः क्रियाभ्यः वृत्तिगणने इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते चापि अधिकाराः अत्र सम्बध्यन्ते, लभ्यन्ते इति भावः। अग्रे उच्यते, तदेव व्याख्यातारं पश्यामः। क्रियाभ्यः वृत्तिगणने इत्येव, नाम तस्य अनुवर्तनं भवति, तदस्माभिः उक्तमेव। शुचि चकारः इत् अपि च क्रियाभ्यः वृत्तिगणनम् इति कस्य अर्थः? कृतसुचः अर्थः। अर्थात् तादृशसंख्याया क्रियाजन्मगणनवृत्त्यर्थे भवति, तस्याः संख्यायाः यः स्वस्य अर्थः तस्मिन् स्वार्थे कृतसुच प्रत्ययः भवति इति भावः। तर्हि कृतसुजर्थः कः? क्रियाजन्मगणनं तावदेव, अथवा आभ्यावृत्तिः, क्रियाभ्यावृत्तिः इति वा। समीचीनं। ततः कथयति अग्रे, शुचिचकारः इति उकारः उच्चारणार्थः।
चकारस्य इतसंज्ञा भवति, उकारः अपि उच्चारणार्थः भवति, स् इत्येव अवशिष्यते। अग्रे उच्यते पूर्ववद् अव्ययत्वम्। नाम यथा कृत्वसुजन्तस्य अव्ययत्वं भवति तद्वदेव सुजन्तस्यापि अव्ययत्वं भवति इति भावः। सम्यक्। ततः तत्र उदाह्रियते मूले द्विर्भुङ्क्ते, द्विस् इति नैव द्वि इति शब्दः भवति। ततः सुच् प्रत्ययः, एवं खलु। तत्र द्विवारं भुङ्क्ते इति अर्थः ज्ञेयः। तर्हि द्वि सुच् द्वि स्, नाम द्वितीयान्तात् तत्र प्रत्ययः भविष्यति। द्वि औ सुच्, ततः औ इत्यस्य लोपः भवति। द्वि सुच् द्वि स सुबुत्पत्तिः भवति, परन्तु तस्य अव्ययादाप्सुपः इत्यनेन लोपः भवति। द्विस्, सस्य ऋत्वविसर्गे सति द्विः इति प्रयोगः तत्र सिद्धः भवति। सम्यक्। इदानीम् अग्रिमम् उदाहरणं यत् मूले दत्तं तद् व्याख्याता कथयन् अस्ति। त्रिरिति भुङ्क्ते इत्यनुषज्यते, नाम गत उदाहरणे यद् भुङ्क्ते इति वर्तते तदपि अत्र आनुषङ्गिकरीत्या लभ्यते इति भावः। अतः त्रिः भुङ्क्ते, तर्हि त्रि इत्यस्मात् तत्र सुच् भवति। वस्तुतः कृतुसुच् प्राप्तः भवति, परन्तु कृतुसुचं प्रबाध्य सुच् भवति एतेन सूत्रेण। अतः द्वि त्रि चतुर् एतेभ्यः कृत्वसुच् न कदापि भवति। द्विकृत्वः त्रिकृत्वः चतुःकृत्वः इत्यादीनि रूपाणि न भवन्त्येव। अतः त्रिशब्दादपि शुचि सति तत्र त्रिः इति प्रयोगः सिद्धः भवति। चतुः भुङ्क्ते इति अत्रापि अर्थः ज्ञेयः, नाम वाक्यम् इत्थम् अत्रापि द्रष्टव्यं। चतुर्वारं भुङ्क्ते इति भावः। तर्हि चतुर् इत्यस्मात् तत्र सुच् प्रत्ययः, चतुर् सुच् चतुर् स इत्यस्यां स्थितौ तत्र शब्दाधिकारे पठितं सूत्रं स्मारयति। किं? रात्सस्य, मूले पश्यन्तु, रात्सस्य चतुः व्याख्याता कथयति चतुर्शब्दात् शुचि चतुर्स इति स्थिते रात्सस्य इति सकारस्य लोपे, नाम सकारस्य लोपे कृते चतुरिति रूपमित्यर्थः। अत्र भुङ्क्ते इत्यनुषज्यते। शुचः यः सकारः वर्तते तस्य लोपः भवति, परन्तु प्रत्ययलक्षणत्वं समाश्रित्य तत्र सुजर्थः तत्र विद्यमानः भवत्येव। यद्यपि चतुर् इत्यस्य लोपात् परं चतुर् इत्यस्य प्रकृतिरूपमेव अवशिष्टं भवति। शुचः सकारस्तु तत्र न स्थितः, तथापि लुप्तश्चेदपि प्रत्ययलक्षणत्वात् तस्य अर्थः नाम सुजर्थः कः? कृत्वसुजर्थः कः? सङ्ख्यायाः क्रियाभ्यः वृत्तिगणनम्। सम्यक्। अतः तत्र चतुः इति प्रयोगः भवति। इदमपि अव्ययं भवति, अस्मात् तदेव सुबुत्पत्तिः भवति, परन्तु अव्ययादाप्सुपः इत्यनेन तस्य लोपः भवति। चतुः इति रूपं सिद्धं भवति। ततः अग्रे उच्यते तत्र सूत्रं वर्तते। तर्हि पश्यन्तु, द्वि इति शब्दादारभ्य सङ्ख्यानां व्यवस्था ज्ञाता। इदानीं प्रथमा सङ्ख्या या अस्ति सा अवशिष्टा, सा का? एक वनवः। तत्रापि अस्ति प्रत्ययविधानं।
तत्र उच्यते किं सूत्रमस्ति अग्रे एकस्य सकृच्च एकस्य इति षष्ठीविभक्तेः एकवचनं भवति सकृत् इति तत्र प्रथमान्तं भवति प्रथमाविभक्तेः एकवचनान्तं च इति अव्ययं भवति एवं खलु प्रकृते संख्यायाः क्रियाभ्यः वृत्तिगणने कृतसुच् इत्यस्मात् सूत्रात् संख्यायाः क्रियाभ्यः वृत्तिगणने इत्यनुवर्तते ततश्च तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते अधिकाराः अपि अत्र लभ्यन्ते सम्यक् कथयति व्याख्याता किं कथयति पश्यामः शेषपूर्णेन सूत्रं व्याचष्टे सकृदित्यादेशः स्यात् इति मूले पश्यन्तु सकृत् इत्यादेशः स्यात् इति कथयति अर्थात् एक इति शब्दः यः वर्तते तस्य स्थाने सकृत् इति आदेशः भवति चात् सुच् प्रकृते च इति ग्रहणसामर्थ्यात् सुच् इति प्रत्ययोऽपि भवति इति भावः एवं खलु उदाहरणं किं सकृत् भुङ्क्ते कथयति एकशब्दात् सुच् प्रत्ययः केन अनेन एव सूत्रेण एकसुच् एकस् सुचः स् अवशिष्यते उकारचकारयोः तु तत्र ग्रहणं न भवति कथयति प्रकृतेः सकृत् इत्यादेशश्च सकृत् इति यः आदेशः सः अनेकाल् वर्तते अतः अनेकाल् षित् सर्वस्य इत्यनेन सूत्रेण समग्रस्य एकशब्दस्य स्थाने सकृत् इति आदेशः भवति सकृत् स अर्थात् सुच् सकृत् सुच् सकृत् स एवं खलु अतः न ततः किं भवति हल्ङ्यादिना सुचः लोपः भवति हल्ङ्यादिना सुचः लोपः न खलु संयोगान्तस्य लोपः इत्यनेन अत्र विद्यमानस्य सुचः लोपः वक्तव्यः सत्यं मूले अस्ति खलु संयोगान्तस्य इति सुचो लोपः इति यदा हल्ङ्यादिना तु सूति सि एतेषामेव अपृक्तस्य लोपः भवति प्रकृते तु सु इत्यस्य सुच् नाम सुचः स न गृह्यते नाम प्रकृते यः सुच् वर्तते तस्य स न गृह्यते क्व सुतिस्य पृक्तं हल अत्र विचारः अपि वर्तते किञ्चन प्रतिपादनम् अथवा विचारोपस्थापनं ग्रन्थकर्ता अत्र करिष्यते अग्रे समीचीनम् अग्रे कथयति अत्र एकशब्दः क्रियाविशेषणम् आं तर्हि सकृत् इति रूपं सिद्धं खलु ततः सुबुत्पत्तिः भवति पुनः तस्यापि अव्ययादाप्सुपः इत्यनेन लोपः भवति सकृत् कोऽर्थः एकवारं तावदेव कथयति अग्रे अत्र एकशब्दः क्रियाविशेषणं सकृत् भुङ्क्ते नाम अत्र एकशब्दस्य स्थाने सकृत् इति आदेशः कृतः खलु तर्हि यः स्थानीयः वर्तते एक इति शब्दः सः शब्दः क्रियायाः विशेषणं भवति क्रिया का भोजनं कथयति एकत्वविशिष्टा भुजिक्रिया इत्यर्थः एकत्वसहिता एकवारं जायते या क्रिया भोजनक्रिया सा क्रियाभेदेन सा क्रिया अपि गृहीतुं शक्या कथयति स्वादुपचति इत्यादौ कथयति इत्यादौ इव नैव इत्यादिवत् एवमस्ति कथयति स्वादुपचति इत्यादिवत् एकं भुङ्क्ते इति प्रयोगे इति प्रयोगे प्राप्ते इदं सूत्रम् इति कैयटः
यत् स्वादु पचति इति कथयामः तर्हि अत्र यथा क्रियाविशेषणत्वेन स्वादु इति प्रयुक्तं तद्वत् प्रकृते एकवारमेव यः खादति तत्र एकं भुङ्क्ते इति प्रयोगः प्राप्तः, सः तु न अपेक्षितः। अतः तादृश अनिष्टे प्रयोगे प्राप्ते प्रकृते एतत् सूत्रम् आरभ्यते एकस्य सकृच्च इति कैयटाचार्यः कथयति। एवं खलु। ततः कथयति एको भुङ्क्ते इत्यत्र तु नायं विधिः प्रवर्तते। कश्चन एकः वर्तते, सः भुङ्क्ते, तत्र अयं विधिः न प्रवर्तते। कुतः? क्रियाग्रहणम् अनुवर्त्य क्रियाविशेषणस्य एव एकशब्दस्य ग्रहणात् इति आस्तान् तावत्। नाम प्रकृतक्रियाविशेषणत्वेन एव एकः शब्दः ग्राह्यः भवति। तत्र कस्यचित् कर्तुः अर्थे एकशब्दः यदि प्रयुक्तः तर्हि तादृशः अर्थः अत्र न ग्राह्यः। अतः एकः भुङ्क्ते अर्थात् एकः कश्चन जनः छागः सिंहः वा भुङ्क्ते इत्यादयः अर्थाः वा तत्र ग्राह्याः इति केचन विचाराः मूले अनुक्तापि अत्र स्पष्टतार्थं व्याख्यात्रा कथिताः। ते यथा सामर्थ्यम् अवगन्तव्याः, अवगन्तुं यत्नो वा विधेयः। अग्रे कथयति ननु संयोगान्तस्य इति सूचः लोपः इति अनुपपन्नम्। एवं खलु। सकृत् स्, सकृत् सुच्, सुचः स अवशिष्यते खलु। सकृत् स् इत्यत्र संयोगान्तस्य लोपः इत्यनेन यः सूचः लोपः यद् उच्यते सः लोपः अनुपपन्नः न सम्भवति इति। कुतः कथयति हल्ङ्याभ्यः इत्येव सुलोपः अत्र युक्तः वा न वा? कुतः कथयति तस्मिन् कर्तव्ये नाम हल्ङ्याभ्यः इति कर्तव्ये संयोगान्तलोपस्य त्रैपादिकस्य असिद्धत्वात् इत्यतः। नाम त्रैपादिकम् असिद्धत्वादेव अत्र प्रवृत्तिं नार्हति। अतः हल्ङ्यादिना हल्ङ्याभ्यो दीर्घात् सुतिस्वृक्तं हल् इत्यनेन सूत्रेण एव अत्र सुचः सकारस्य लोपः भवतु। एवं खलु। किञ्च तत्र सूतिसि अपृक्तं हल् सु इति वर्तते अपि खलु। अतः सुचः सु अपि ततः गृह्यताम्। अतः हल्ङ्यादिना एव लोपः उच्यताम् इत्यतः आह। अतः कथयति तथा नास्ति भोः, न तु हल्ङ्याबिति सिच इवेति। मूले पश्यन्तु संयोगान्तस्य सुचो लोपः न तु हल्ङ्याप् इति। नाम हल्ङ्याभ्यो दीर्घात् सुतिस्पृक्तं हल् इत्यनेन तु लोपः न भवति। कुतः? अभैत् सीत् इत्यत्र सिच इव सुचोऽपि तदयोगात् इति। एवं खलु। हल्ङ्यादिसूत्रपठनवेलायां प्रत्युदाहरणचर्चायाम् अस्माभिः सिचः सकारः कुतो न गृह्येत इत्यत्र अभैत् सीत् इति प्रत्युदाहरणमादाय तत्र चर्चा कृता आसीत्। भवन्तः स्मरेयुः। सा चर्चा स्पष्टा अस्ति। तर्हि अत्र किमपि वक्तव्यमिति नास्ति, तथापि उच्यते। व्याख्याता कथयन् अस्ति किम्? अभैत् सीत् इत्यत्र सिचोलोपनिवृत्तये। एवं खलु। यदि अत्रापि हल्ङ्यादिसूत्रे सि इत्यनेन अस्य सिचः सि यः वर्तते तस्य सकारस्यापि ग्रहणं स्यात्, तर्हि हलः परत्वात् अत्र विद्यमानस्य सकारस्यापि लोपः स्यात्। अभैतीत् इति अनिष्टं रूपं स्यात्। परन्तु कथयति सिचलोपनिवृत्ते हल्ङ्याप् इत्यत्र सिज्ग्रहणेन सिचो न ग्रहणं। हल्ङ्यादि इति सूत्रे सिज्ग्रहणेन नाम सिचः अपि सि अवशिष्यते इति कृत्वा तस्य सिचः ग्रहणं भवति इति नास्ति। कुतः? तत्साहचर्यात् सुग्रहणेनापि सुजयन्न गृह्यते इति भावः। नाम तत्साहचर्यात् सुग्रहणेन अपि सुच् अयं नाम अयं सुच् न गृह्यते इति भावः। एवं खलु। तत्र साहचर्यादित्युक्तं खलु। नाम सु प्रत्ययः वर्तते, सुबन्तप्रत्ययः वर्तते।
ति इत्यपि तत्र प्रत्ययः नाम तिङन्तप्रत्ययः गृह्यते। सि इति तत्र तिङन्तप्रत्ययसाहचर्यकारणात् तत्र सि इति यः मध्यमपुरुषस्य एकवचने सिप् इति भवति सः एव गृह्यते, अन्यः न गृह्यते। कुतः? साहचर्यात्, सहचरिता सहचरितयोः सहचरितस्यैव ग्रहणम् इत्युक्तत्वात्। वा न वा? तद्वत् प्रकृते अपि सु इत्यनेन सुऔजस् अमौढ्षस् इति प्रत्ययस्य एव ग्रहणं भवति, परन्तु सुचः सु इत्यस्य ग्रहणं न भवति। तदेव यथा अभैत्सि इत्यत्र सिचः इव सुचोपि तदयोगात्, नाम सिचः ग्रहणं तत्र सि इत्यनेन न भवितुमर्हति, तद्वत् तत्र विद्यमानेन सु इत्यनेन सुचः ग्रहणं न भवितुम् अर्हति। एवं खलु? तत्र नाम सि इत्यत्र तु अङ्गीकुर्मः, नाम तिङन्त ति इति वर्तते, अतः तिङन्त ति इति ग्रहणसामर्थ्यात् तत्र सि इत्यपि प्रत्ययः एव गृह्यते। वा न वा? प्रातिपदिकात् नाम धातोः विधीयमानः साक्षात् प्रत्ययः तत्र गृह्यते, तिङ् प्रत्ययः एव तत्र गृह्यते। किञ्च सु इति तु तत्र प्रथमाविभक्तेः एकवचनान्तमेव गृह्यते इत्युच्यते खलु। परन्तु तस्मात् सुच नाम तिङः तिपः साहचर्यात् सि इति तत्र तिङ् प्रत्ययः एव ग्राह्यः, ति इत्यस्य साहचर्यात् सि इत्येव प्रत्ययः ग्राह्यः इति तु अवगम्यते। परन्तु सु इत्यस्य नाम सु यथा यादृशः प्रत्ययः वर्तते तद्वत् सुच अपि वर्तते खलु। तर्हि तत्र निरनुबन्धकस्य यदि ग्रहणं वर्तते तर्हि सानुबन्धकस्य अस्य सुचः ग्रहणं तत्र न स्यात्। एवं किल? इत्येवमेव किल? कथयति सिजग्रहणेन सिचो न ग्रहणं तत्साहचर्यात् ग्रहणेनापि सुचः न सुजयन् न गृह्यते इति भावः। नाम तदेव सुप्रत्ययः अपि तत्र साहचर्यकोटौ एव अन्तर्भाव्यते। एवं खलु? नाम यथा सि इत्यनेन सिच् गृहीतुं न शक्यते, तद्वत् सु इत्यनेन सुच् अपि गृहीतुं न शक्यते। नाम सि प्रत्ययवत् सुप्रत्ययसन्दर्भे अपि भवद्भिः तत्र चिन्तनं कर्तव्यं। तथैव तत्रापि सिद्धान्तः अवगन्तव्यः। साहचर्यवशादेव अयं सिद्धान्तः प्रतिपाद्यते इत्यतावानेव विशेषः वर्तते, नान्यः कोऽपि। समीचीनम् इति अस्मिन् सूत्रे एतावान् विषयः वर्तते। इदानीम् अग्रिमं सूत्रं प्रविशामः। अग्रे सूत्रं वर्तते विभाषा बहोर्धा विप्रकृष्टकाले इति। तत्र विभाषा इति एकं पदं भवति, प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनं। ततः द्वितीयं पदम् अत्र भवति बहोः इति। एवं किल? विभाषा इति प्रथमान्तम् इत्युक्तमेव, बहोः इति तु पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। कस्य शब्दस्य? बहु इति शब्दस्य। धा
धा इति प्रथमान्तं भवति। अग्रे सूत्रं वर्तते, क्षन्तव्यः, पदं वर्तते अविप्रकृष्टकाले। अविप्रकृष्टकाले इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। सप्तम्यन्तं भवति। सप्तमीविभक्तेः एकवचनान्तं भवति। कथं विग्रहः इति चेत् न विप्रकृष्टः अविप्रकृष्टः, एवं खलु। अविप्रकृष्टः कालः यस्य तद् अविप्रकृष्टकालं तस्मिन् अविप्रकृष्टकाले इति। प्रकृते संख्यायाः क्रियाभ्यः वृत्तिगणने कर्तुसूचि इत्यस्मात् सूत्रात् संख्यायाः क्रियाभ्यः वृत्तिगणने इति अनुवर्तते। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते च अधिकाराः अत्र अनुवर्तन्ते। ततः सूत्रार्थः द्रष्टव्यः वर्तते। तत्र कथयति, व्याख्याता कथयति, मूलेऽपि उक्तो वा सूत्रार्थः? आम्, उक्तः। किमुक्तम्? आदौ अविप्रकृष्ट इति शब्दस्य अर्थः एव उक्तः। कथम्? अविप्रकृष्टः आसन्नः इति। अविप्रकृष्टशब्दस्य अर्थः आसन्नः इति भवति। विप्रकृष्टः अर्थात् यः आसन्नः न भवति, दूरे भवति, विलम्बितः वा भवति। अविप्रकृष्टस्तु आसन्नः अथवा शीघ्रम् इति कथयति। अग्रे तत्र उक्तम्, अग्रे साक्षात् उदाहरणमेव दत्तं। सूत्रार्थः व्याख्यात्रा उच्यमानः वर्तते। किं कथयति? अविप्रकृष्टकालिकक्रियाजन्मगणनवृत्तेः बहुशब्दात् धा प्रत्ययः वा स्यात् इति। अविप्रकृष्टकालिकः क्रियाजन्मगणनवृत्तिः यः शब्दः कः बहु, तस्मात् धा प्रत्ययः विकल्पेन भवति, पक्षे कर्तृसुच् भवति। एवं किल? उदाहरणं दीयते। बहुधा बहुकृत्वो वा दिवसस्य भुङ्क्ते इति। नाम दिवसे बहुवारं बहुकृत्वः भुङ्क्ते, बहुधा भुङ्क्ते। तत्र बहुशब्दात् धा प्रत्ययः सति बहुधा इति सिद्ध्यति। इदमपि अव्ययम् एव भवति। कृत्वसुजन्तस्तु अव्ययत्वं भजते एव इति पूर्वमपि उक्तम्। अतः बहुकृत्वः बहुधा। अर्थः कः अवगम्यते? कथयति, दिवसे प्रातः संगवाद्यवयवहित प्रातः संगवादि, एवं वा? अवयव प्रातः संगवादि अव्यवहितकालिकोत्पत्तिविशिष्टा भोजनक्रिया इत्यर्थः। प्रातः संगशब्देन प्रातः संगवादि, प्रातः संगवात् अव्यवहित इति वा? संगशब्देन अत्र किं गृहीतं स्यात्? आम्, तत्र संगव इति शब्दः अकारान्तः भवति। संगताः गावः दोहनार्थं यत्र, तत्र प्रातःकालात् परं मुहूर्तत्रयं यद्भवति, मुहूर्तत्रयं नाम कालविशेषः, मुहूर्तं नाम कालविशेषः, तादृशकालविशेषत्रयं यद्भवति तत् संगवः इत्युच्यते। सम्यक्। तर्हि कथयति व्याख्याता, आम्, दिवसे प्रातः संगवादि अव्यवहितकालिकोत्पत्तिविशिष्टा भोजनक्रिया। एवं खलु?
नाम प्रातरारभ्य तत्र अग्रे मुहूर्तत्रयं यद् वर्तते तत्र झटिति समीपे शीघ्रं शीघ्रम् आसन्ना या प्रक्रिया प्रवृत्ता सा प्रक्रिया विप्रकृष्टक्रिया वर्तते, विप्रकृष्टभोजनक्रिया वर्तते। नाम प्रातः भुक्तम् एकं तु 8 पुनः 10 भुक्तं, पुनः 11 भुक्तम्, एवं रीत्या समीपे एव या भोजनक्रिया समीपे एव यस्याः भोजनक्रियायाः कालः वर्तते तादृशभोजनक्रिया अत्र विप्रकृष्टार्थत्वं भजते। अतः अत्र कर्तुषु च अपि च धाः प्रत्ययो भवति इति भावः। प्रत्युदाहरणे इतोपि स्पष्टी भविष्यति। पश्यन्तु किं कथयति। मूले पश्यामः। आसन्नकाले किं बहुकृत्वो मासस्य भुङ्क्ते। तत्र केवलं बहु कृतसुजप्रत्ययः एव। एवं किल, नाम प्रकृते आसन्नकालत्वं नास्ति, नाम अविप्रकृष्टत्वं नास्ति, परन्तु विप्रकृष्टत्वमेव वर्तते। बहुकृत्वः खादति सत्यं, परन्तु आसन्नत्वं नास्ति, नाम अविप्रकृष्टत्वम् अत्र नास्ति। मासे कदा वा एकं दिनं खादति, दिनद्वयं न खादति, सप्ताहं यावत् न खादति, पुनः ततः अनन्तरं खादति। कश्चन सन्यासी यति बुभुक्षा यस्य वशे वर्तते, अतः तत्र आसन्नत्वाभावात् धाः प्रत्ययोऽपि न भवति। आम्, सः बहुषु पर्यायेषु भुक्तवान् इति कृत्वा कृत्वसुच् तु भवति। व्याख्याता कथयति अग्रे, कृतोर्थप्रयोगे कालयधिकरणे इति दिवसात् षष्ठीति हरदत्तः इति। मूले उदाहरणमस्ति खलु, बहुधा बहुकृत्वो वा दिवसस्य भुङ्क्ते, तर्हि दिवसस्य इत्यत्र षष्ठी कुतः? तत्र कृतोर्थप्रयोगे कालेधिकरणे इति सूत्रम् अस्माभिः पूर्वं पठितं कारकेषु, तेन अत्र षष्ठी भवति इति हरदत्ताचार्यः काशिकायाः व्याख्याता, पदमञ्जरीव्याख्यायाः रचयिता कथयति। शेषत्वविवक्षायां षष्ठी इति तु नवीना, नाम अत्र सम्बन्धषष्ठी एव भवति भोः, षष्ठी शेषे, शेषषष्ठी वर्तते इति नवीनाः केचन आचार्याः तथा प्रतिपादयन्ति। एवं खलु इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रे अत्र सूत्रं भवति तत्प्रकृतवचने मयट् इति। तत्प्रकृतवचने प्रकृते प्रथमं पदं भवति तत् इति, एवं खलु। प्रथमान्तं पदं भवति, प्रथमाविभक्तेः एकवचनान्तं। प्रकृतवचने इति सप्तम्यन्तं भवति। मयट् इति प्रथमान्तं पदं भवति। प्रकृतवचनस्य अर्थः स्वयमेव अत्र उच्यमानः वर्तते, नाम तस्य विग्रहपूर्वकं स्वयमेव व्याख्यानं मूले करिष्यते। प्रकृते प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः इत्येते अधिकाराः अनुवर्तन्ते। समीचीनं। कथयति व्याख्याता, प्राचुर्येणेति मूले पश्यन्तु, प्राचुर्येण प्रस्तुतं प्रकृतम्, एवं किल। प्राचुर्येण प्रस्तुतं भवति तत् प्रकृतं भवति। तस्य वचनं प्रतिवचनं, तस्य वचनं प्रतिपादनं, प्रकृतवचनम् इत्युक्तं खलु, तस्य वचनं प्रतिपादनम् इति कथयति। अस्मिन् विषये व्याख्याता अपि कथयन्नस्ति, सोऽपि द्रष्टव्यः। कथयति प्राचुर्येण इति बहुलतया उपस्थितं, प्रकृतशब्देन विवक्षितम् इत्यर्थः। बहुलतया उपस्थितं, प्राचुर्येण प्रस्तुतं नाम बहुलतया उपस्थितम्। उपसर्गबलात् इति भावः, नाम अयमर्थः उपसर्गबलात् लभ्यते। सम्यक्। अग्रे अत्र
प्रतिपादनम् इत्यादिकं यद् व्याख्यातं मूले तद्विषये व्याख्याता अग्रे कथयन्नस्ति तद् वयं सर्वम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु स्वार्थिकप्रकरणस्यास्य अस्माकं क्रमे तत्र 9मः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।